ओम श्री कार्तिकेयाय नमः। श्री स्कंदस्तोत्रम महाभारते। मार्कंडेय उवाच आग्नेयश्चैव स्कंदश्च दीप्तकीर्तिरनामयः मयूरकेतुर्धर्मात्मा भूतेषु महिषार्धनः कामजित् कामतः कान्तः सत्यवाग्भुवनेश्वरः शिशुः शीघ्रः शुचिश्चण्डो दीप्तवर्णः शुभाननः अमोघस्त्वनघो रौद्रः प्रियश्चन्द्रानसस्तदा दीप्तशक्तिः प्रशान्तात्मा भद्रकुक्कुटमोहनः षष्टिप्रियश्च धर्मात्मा पवित्रो मातृवत्सलः कन्या भर्ता विभक्तश्च स्वाहेयो रेवतीसुतः प्रभुर्नेता विशाखश्च नैगमेयः सुदश्चरः सुव्रतो ललितश्चैव बालक्रीडनकप्रियः खचारी ब्रह्मचारी च शूरः शरवणोद्भवः विश्वामित्रप्रियश्चैव देवसेनाप्रियस्तथा वासुदेवप्रियश्चैव प्रियः प्रियकृदेवतु नामान्येतानि दिव्यानि कार्तिकेयस्य यः पठेत् स्वर्गं कीर्तिं धनं चैव स लभेन्नात्र संशयः स्तोष्यामि देवैरुषिभिश्च जुष्टं शक्त्या गुहं नामभिरप्रमेयम् षडाननं शक्तिधरं सुवीरं निबोध चैतानि कुरु प्रवीर ब्रह्मण्यो वै ब्रह्मजो ब्रह्मविच्च ब्रह्मेशयो ब्रह्मवतां वरिष्ठः ब्रह्मप्रियो ब्राह्मणः सर्वमन्त्री त्वं ब्रह्मणां ब्राह्मणानां च नेता स्वाहा स्वधा त्वं परमं पवित्रं मन्त्रस्तुतस्त्वं प्रतितः षडच्चिः संवत्सरस्त्वमृतवश्च षड्वै मासार्धमासाश्च दिनं दिशश्च त्वं पुष्कराक्षस्त्वरविन्दवक्त्रः सहस्रचक्षोऽसि सहस्रबाहुः त्वं लोकपालः परमं हविश्च त्वं भावनः सर्वसुरासुराणां त्वमेव सेनाधिपतिः प्रचण्डः प्रभुर्विभुश्चाप्यदशक्रजेता सहस्रभूस्त्वं धरणी त्वमेव सहस्रतुष्टिश्च सहस्रभुक् च सहस्रशीर्षस्त्वमनन्तरूपः सहस्रपात्वं दशशक्तिधारी गंगासुतस्त्वं स्वमतेन देव स्वाहा महीकृत्तिकानां तथैव त्वं क्रीडसे षण्मुखकुक्कुटेन यथेष्ट नानाविधकामरूपी दीक्षासि सोमो मरुतः सदैव धर्मोऽसि वायुरचलेन्द्र इन्द्रः सनातनानामपि शाश्वतस्त्वं प्रभुः प्रभूणामपि चोग्रधन्वा ऋतस्य कर्ता दितिजान्तकस्त्वं जेता रिपूणां प्रवरः सुराणां सूक्ष्मं तपस्तत्परमं त्वमेव परावरज्ञोऽसि परावरस्त्वं धर्मस्य कामस्य परस्य चैव त्वत्तेजसा कृत्स्नमिदं महात्मन् व्याप्तं जगत्सर्वसुरप्रवीर शक्त्या मया संस्तुतलोकनाद नमोऽस्तु ते द्वादशनेत्रबाहो अतः परमं वेद्मि गतिं न तेऽहं स्कन्दस्य यैदं विप्रः पठेज्जन्म समाहितः श्रावयेद् ब्राह्मणेभ्यो यः शृणुयाद्वाद्विजेरितं धनमायुर्यशो दीप्तं पुत्रान् शत्रुजयं तदा सपुष्टितुष्टि सम्प्राप्य स्कन्दसालोक्यमाप्नुयात् इति श्रीमन्महाभारते अरण्यपर्वणि स्कन्दस्तोत्रम्। ओम श्री सुब्रह्मण्याय नमः।